कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं अस्ति वा कृष्णः परीक्षार्थं गतवान् इति अहम् एवं मन्ये। एवं परीक्षा सम्पूर्णा सञ्जाता वा? एवं भवान् कदा ददाति? भवतु, इदानीं पाठं तावत् करोमि, चिन्तनादिकम् अनन्तरं पृच्छामि। भवतु। अनन्तरं सूत्रं विद्यते इदानीं कृत्तद्धितसमासाश्च इति। इदमपि प्रातिपदिकसंज्ञासूत्रं, प्रातिपदिकसंज्ञाविधायकं सूत्रं वर्तते। कृत्तद्धितसमासाः च इति पदच्छेदः द्विपदात्मकं सूत्रमिदं। तत्र एवं विग्रहवाक्यं भवति, कृत् च तद्धितश्च समासश्च कृत्तद्धितसमासाः इतरेतरद्वन्द्वसमासः। कृत् तद्धित इति पूर्वाचार्याणां संज्ञा एषा। एवं तथा च कृत् इति प्रत्ययाः भवन्ति, पूर्वाचार्याः एवं संज्ञां कृतवन्तः इति। एवं समसनं समासः, अर्थात् यत्र पदानाम् एकीकरणं क्रियते तस्य समासः इति कथ्यते। तत् सर्वमपि समासप्रकरणे इतोपि स्फुटतया अवगन्तुं शक्यते। भवतु नाम अत्र पूर्वसूत्रात् अर्थवतदातुरप्रत्ययः प्रातिपदिकम् इति सूत्रात् प्रातिपदिकम् इति पदम् अनुवर्तते। अत्र बहुवचनान्ततया विपरिणम्यते। तथा च अत्र कृत् इत्युक्ते कृदन्तः स्वीक्रियते। कुतः? पूर्वमेव उक्तं वर्तते, प्रत्ययग्रहणे तदन्तग्रहणम् इति नियमः वर्तते इति कृत्वा, तथा च अनया परिभाषया प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषया कृत् तद्धितयोः तदन्तग्रहणं भवति। अतः कृदन्तः तद्धितान्तः इति भवतः। तथा च कुतः एवं स्वीकरणीयम् इत्युक्ते, यद्यपि कृत् तद्धितान्तयोः अर्थवत्वात् पूर्वसूत्रेणैव प्रातिपदिकसंज्ञायाः सिद्धौ अत्र सूत्रे कृत्तद्धितग्रहणं किमर्थम् इति प्रश्नः। अवगतं वा? कृत्तद्धितान्तयोः अर्थवत्वात् तथा च पूर्वसूत्रेणैव प्रातिपदिकसंज्ञायाः सिद्धौ अत्र सूत्रे किमर्थं कृत्तद्धितान्तग्रहणं क्रियते इति प्रश्नः। समाधानं तु एवं भवति, तत्र सूत्रे अप्रत्ययः इत्यस्य प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा इति तत्र व्याख्यानं कृतं वर्तते। तथा च एतादृशव्याख्यानस्वीकारात् कृत्तद्धितान्तयोः प्रत्ययान्तत्वात् अथवा प्रत्ययत्वाद्वा पूर्वसूत्रेण प्रातिपदिकसंज्ञायाः अप्राप्तौ अनेन सूत्रेण भवितव्यम् इति अस्मिन् सूत्रे कृत् तद्धितान्तग्रहणं कृत्तद्धितग्रहणं कृतवन्तः। अवगतं वा? एवञ्च अनन्तरं पश्यामः, सः विषयः इतोपि समासपर्यन्तं नागतवान् अहम्, अनन्तरं पश्यामः। एवञ्च कृत्प्रत्ययान्ताः तद्धितप्रत्ययान्ताः एवं समासाः च प्रातिपदिकसंज्ञाः स्युः इति सूत्रस्य फलितः अर्थः भवति। तत्र कृत्तद्धितसमासाश्च इत्यत्र चकारः वर्तते, चकारः। तथा च चकारः अनुक्तस्य समुच्चयार्थः च इति। अनुक्ताः तु अनर्थकाः निपाताः भवन्ति, अनर्थकाः निपाताः। अर्थात् चादिगणः इति अव्ययानि सन्ति, चादिगणि तत्र अनर्थकाः केचन निपाताः सन्ति। तत्र निपातसंज्ञां वदन्ति, निपात एकाजनाङ् इत्यादि सूत्रेण। तत्र अनर्थकाः अपि सन्ति, तेषामपि प्रातिपदिकसंज्ञा आवश्यकः। यदि तस्य प्रातिपदिकसंज्ञा न भवति, च इत्यादीनां पदत्वम् एव न भवति। अतः तेषामपि पदत्वसम्पादनार्थं प्रातिपदिकसंज्ञा आवश्यकः।
अनन्तरं तत्र प्रातिपदिकसंज्ञायां सत्यां सुबुत्पत्तिः भवति, अनन्तरं तस्य लोपादिकमपि भवति इति। अतः तेषां समुच्चयार्थं च शब्दः अत्र वक्तव्यः इति। इदानीं कृष्णः पृष्टवान् समासग्रहणं किमर्थम् इति। अयमेव प्रश्नः इति मन्ये। अहं वदामि, समासस्य ग्रहणम् अर्थात् समासग्रहणस्य किं फलं विद्यते, कुतः अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति पूर्वसूत्रे अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इत्युक्तं। तथा च राजपुरुष इति समासः अर्थवान् एव, एवं खलु, अर्थवान् वर्तते। राजपुरुष इति समासः, राज्ञः पुरुषः राजपुरुषः इति समासः क्रियते। तथा च राजपुरुष इत्यस्ति, अयं समासः अर्थवान् वर्तते। न धातुः न प्रत्ययः न वा प्रत्ययान्तः, तथा च प्रत्ययान्तः अपि न भवति, अर्थवत् शब्दस्वरूपं वर्तते। अतः तथा च तत्र पूर्वसूत्रेणैव प्रातिपदिकसंज्ञायां सिद्धौ किमर्थम् अत्र समास इति ग्रहणं क्रियते अस्मिन् सूत्रे इति प्रश्नः। अवगतः प्रश्नः? प्रश्नः अवगतः खलु? परन्तु तत्र एवं समाधानं, भोः पूर्वसूत्रेण कथं सिद्ध्यति, कुतः इत्युक्ते राजपुरुष इत्यत्र किं वर्तते, राज्ञः पुरुषः राजपुरुषः इति। यद्यपि पुरुषः इत्यत्र यद्यपि तत्र सुप्रत्ययः वर्तते, राज्ञः इत्यत्रापि सुप्रत्ययः वर्तते, तथा च प्रत्ययान्तत्वात् राजपुरुष इति शब्दः शब्दस्वरूपं प्रत्ययान्तः वर्तते, एवं खलु? तथा च शब्दस्वरूपं प्रत्ययान्तः वर्तते इति कृत्वा तस्य पदसंज्ञा अर्थात् प्रातिपदिकसंज्ञा कथं भवति, प्रातिपदिकसंज्ञा नास्ति तत्र। अतः अनेन सूत्रेण वक्तव्यं, प्रातिपदिकसंज्ञा सिद्ध्यर्थम् अत्र समासग्रहणं कर्तव्यम्, अतः समास इति ग्रहणं कृतवन्तः इति समाधानं वक्तव्यं। परन्तु भोः अथापि पूर्वसूत्रेणैव प्रातिपदिकसंज्ञा भवति। कथम् इति चेत्, भवन्तः प्रत्ययान्तं वर्जयित्वा इत्यस्य मनसि एवं व्याख्यानं कृतवन्तः इति मन्ये अहं। किमिति, प्रत्ययान्तः इत्युक्ते प्रत्ययः अन्तः यस्य तत् अथवा यस्य सः प्रत्ययान्तः इति, एवं भवतां मनसि वर्तते इति मन्ये, एवं खलु? प्रत्ययः अन्तः यस्य सः प्रत्ययान्तः, अर्थात् प्रत्ययः अन्ते वर्तते चेत् तादृशशब्दस्वरूपम् इति भवता अङ्गीकृतम्, अर्थात् मनसि चिन्तितम् इति मन्ये। परन्तु वयं न तथा व्याख्यानं कुर्मः। अर्थात् अत्र प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषा वर्तते खलु, सा परिभाषा तावत् एवं वर्तते, भोः प्रत्ययः यस्मात् विहितः तदादि तदन्तम् एव शब्दस्वरूपं प्रत्ययान्तशब्देन गृह्यते इति। अर्थात् तदादि तदन्तशब्दस्वरूपं प्रत्ययान्त पदं भवति इति, प्रत्ययान्तं भवति इति। प्रत्ययः यस्मात् विहितः तदादि तदन्तशब्दस्वरूपं भवति इति। तथा च प्रत्ययान्तः नाम एतादृशः प्रत्ययान्तः इति स्वीक्रियते। तथा च इदानीं पश्यतु, राजपुरुष इत्यत्र तावत् विग्रहवाक्यं कथं भवति, राज्ञः पुरुषः राजपुरुषः इति। अत्र कश्चन शास्त्रविशेषविषयः वर्तते, तत्र शास्त्रान्तर्भूतः विषयः। यद्यपि अस्माकं वैयाकरणानां मते राज्ञः पुरुषः राजपुरुषः इत्यत्र इदं राज्ञः पुरुषः इति वर्तते खलु, तत् लौकिकविग्रहवाक्यम् इत्युच्यते, लौकिकविग्रहवाक्यम् इति। तत्र यद्यपि राज्ञः इति षष्ठीविभक्तिः, पुरुषः इति प्रथमाविभक्तिः, तत्र प्रथमाविभक्तिः षष्ठीविभक्तिः चेत् राजन्, राज्ञः इत्यत्र राजन् ङस् प्रत्ययः, पुरुष सुप्रत्ययः। तथा च तत्र राजन् ङस् पुरुष सु इति
अलौकिकविग्रहवाक्यम् अर्थात् शास्त्रीयविग्रहवाक्यम् इत्युच्यते एवं खलु शास्त्रीयविग्रहवाक्यम् अर्थात् अलौकिकविग्रहवाक्यम् इत्युच्यते तत्र किं भवति इत्युक्ते तत्र राजन् ङस् पुरुषसु इत्यवस्थायां तत्र ङस् प्रत्ययः केन विहितः राजन् इति शब्दात् विहितः एवं खलु एवं तथा च राजन् इति शब्दात् विहितः वर्तते ङस् प्रत्ययः एवं सुप्रत्ययः पुरुष इति शब्दात् विहितः वर्तते सुप्रत्ययः तथा च तदादि तदन्तम् एव अर्थात् पुरुष इति शब्दस्य सुप्रत्ययः भवति चेत् तदादि शब्दस्वरूपं नाम पुरुष इति शब्दस्वरूपं तदन्तं नाम तदेव अर्थात् पुरुष इति शब्दस्वरूपं तस्यैव प्रत्ययान्तत्वम् एवमेव राजन् ङस् इत्यवस्थायां ङस् प्रत्ययः राजन् शब्दात् विहितः इति कृत्वा तदादि शब्दस्वरूपं नाम तस्यैव अर्थात् राजन् इति शब्दस्यैव किं भवति प्रत्ययान्तत्वं वर्तते इति वक्तुं शक्यते परन्तु राजपुरुष इति समुदायः वर्तते खलु समुदायः तस्य अर्थात् समुदायादुपरि प्रत्ययः विहितः वा किं भो समुदायादुपरि प्रत्ययः विहितः वा समासानन्तरं कदा विधीयते इतोपि प्रातिपदिकसंज्ञा नास्ति प्रत्ययः कथं विधीयते समासानन्तरं विधीयते चेत् अत्र समासग्रहणं कर्तव्यमेव भवति एवं तथा च तत्र इदानीं राजपुरुष इति समुदायः वर्तते राजपुरुष इति समुदायात् प्रत्ययः विहितः वा नैव विहितः तत्र सन्देहः किमर्थम् अहम् इदानीम् उक्तवान् प्रत्ययान्तः इत्युक्ते कीदृशः स्वीकरणीयः इत्युक्ते यस्मात् विहितः तदा अर्थात् प्रत्ययः यस्माद् विहितः तदादि तदन्तम् एव प्रत्ययान्तशब्देन गृह्यते इति अर्थात् यस्माद् विधीयते राजन् इत्यस्मात् ङस् प्रत्ययः विधीयते चेत् तदादि तदन्तशब्दस्वरूपम् एव प्रत्ययान्तः भवति एवमेव पुरुषशब्दात् सुप्रत्ययः भवति चेत् पुरुषशब्द एव तदादि तदन्तशब्दस्वरूपं भवति तथा च तस्यैव प्रत्ययान्तत्वं वर्तते न तु राजपुरुष इत्यस्य किमर्थम् इत्युक्ते राजपुरुष इति समुदायात् प्रत्ययः न विहितः अवगतं वा भोः कः सन्देहः कृष्ण न सन्देहः एवं तथा च अत्र राजपुरुष इत्यस्य प्रत्ययान्तत्वं वक्तुं शक्यते वा नैव शक्यते तथा च न धातुः अपि च न प्रत्ययः प्रत्ययान्तः अपि न वर्तते अर्थवत् शब्दस्वरूपं वर्तते अतः पूर्वसूत्रेणैव अत्र समासस्य अर्थात् राजपुरुष इत्यस्य प्रातिपदिकसंज्ञा भवत्येव एवं खलु तथा च अनेन सूत्रेणैव प्रातिपदिकसंज्ञायां सिद्धौ किमर्थम् अस्मिन् सूत्रे कृत्तद्धितसमासाश्च इति सूत्रे किमर्थं तत्र समासग्रहणं कृतं वर्तते इति समासग्रहणं कृतं वर्तते इति प्रश्नः एवं वा अत्र इदानीम् उच्यते सत्यं भोः पूर्वसूत्रेणैव अत्र प्रातिपदिकसंज्ञा सिद्धा तथापि अत्र समासग्रहणं कृतं चेत् सिद्धे सत्यारभ्यमाणः विधिः नियमार्थम् इति कश्चन नियमः वर्तते पूर्वमपि आगतमिति मन्ये अयं नियमः आगतः इति मन्ये तथा च सिद्धे सत्यारभ्यमाणः विधिः नियमार्थम् इति नियमाय कल्प्यते तथा च कः नियमः इत्युक्ते तत्र दीक्षितः अर्थात् दीक्षितः वदति समासग्रहण यत्र संगाते पूर्वो भागः पदं तत्र चेद्भवति तर्हि समासस्यैव इति नियमः अर्थात् यत्र संगाते पूर्वो भागः पदं तत्र चेद्भवति तर्हि समासस्यैव इति भवति अर्थात् इदानीं पश्यन्तु इदानीं किं भवति
यत्र संघाते, संघाते नाम समुदायः इति, समुदाये इत्यर्थः। अर्थात् इदानीं यत्र संघाते पूर्वो भागः पदं तत्र चेद्भवति तर्हि समासस्यैव इति। तथा च इदानीं किं भवति, यत्र संघाते राजपुरुष इति संघाते, राजपुरुष इति संघाते पूर्वो भागः पदम्, एवं खलु, राज इति पदं वर्तते, तस्य पदत्वं वर्तते खलु, तथा च पदत्वं वर्तते इति कृत्वा राज इति पदं तत्र चेद्भवति तर्हि समासस्यैव इत्युक्ते समासस्यैव प्रातिपदिकसंज्ञा भवति। तथा च राजपुरुष इत्यस्य प्रातिपदिकसंज्ञा भवति। भोः अस्य नियमस्य प्रयोजनं किम् इति चेत् तेन वाक्यस्य न इति वदति। वाक्यस्य न कुतः इत्युक्ते पश्यन्तु, इदानीं किमिति, रामः वनं गच्छति इत्यस्ति इति स्वीकरोतु। एकं वाक्यं वर्तते, तत्र रामः वनं गच्छति इत्यत्र रामः पाठं पठति, रामः वनं गच्छति इत्यादि, तत्र रामः पाठं पठति इत्यस्ति चेत् तदा यत्र संघाते रामः वनं गच्छति इति संघाते पूर्वो भागः पदं, पूर्वभागः पदं नाम तत्र रामः इति पदं वर्तते, तत्र चेद्भवति तर्हि समासस्यैव इति यदि नियमः न स्यात् तर्हि अत्रापि रामः वनं गच्छति इति सम्पूर्णस्य वाक्यस्यापि प्रातिपदिकसंज्ञा स्यात्। अवगतं वा? तथा च यदि समासस्यैव इति नियमः क्रियते तर्हि किं भवति, तत्र वाक्यस्य न भवति। नो चेत् तत्र पूर्वसूत्रेण अर्थात् अर्थवदधातुरप्रत्ययः इति सूत्रेण वाक्यस्यापि प्रातिपदिकसंज्ञा स्यात्। किमर्थमित्युक्ते तत्र वाक्यं तावत् किं धातुः वर्तते, रामः वनं गच्छति इति, केवलं केवलं गच्छति इति धातुः स्यान्नाम, परन्तु रामः वनं गच्छति इति धातुः वा? नैव। प्रत्ययः वा? प्रत्ययान्तः वा? तथा च अर्थवत् शब्दस्वरूपं वर्तते, तथा च तस्यापि प्रातिपदिकसंज्ञा स्यात्। इदानीं समासग्रहणं सिद्धे अपि पुनः समासग्रहणं कृतवन्तः, तेन नियमः जायते। इदानीं यत्र संगाते पूर्वो भागः पदं तत्र चेद्भवति तर्हि समासस्यैव इति नियमः। तथा च तत्र चेद्भवति अत्र यत्र संगाते पूर्वो भागः पदं नाम राजपुरुष इत्यत्र राज इति पदं तत्र चेद्भवति तर्हि समासस्यैव इति उक्तत्वात् समासः भवति चेत् तत्र प्रातिपदिकसंज्ञा भवति, वाक्यस्य न भवति इति अर्थः, एवम् अर्थः जायते। इदानीम् अभिप्रायः जायते। अवगतं वा? यत्र संघाते पूर्वो भागः पदं, यत्र संघाते अर्थात यत्र समुदाये, यत्र समुदाये अर्थात रामः वनं गच्छति इति समुदाये पूर्वभागः, पूर्वभागः नाम रामः इति भागः, कः पूर्वः भवति सः एव पूर्वभागः। तथा च पूर्वभागः राम इति पदं तत्र चेद्भवति, तत्र इत्युक्ते तादृशसमुदाये, तादृशसमुदाये भवति चेत् प्रातिपदिकसंज्ञा तर्हि समासस्यैव, तादृशसमुदायस्य भवति चेत् प्रातिपदिकसंज्ञा समासस्यैव न भवति, न तु वाक्यस्य भवति इत्यभिप्रायः। अवगतं वा? एवम् अवगतं वा? तथा च इदानीम् अत्र पुनः एकः समस्या आगच्छति। इदानीं पश्यतु भोः, इदानीं यत्र संगाते पूर्वो भागः पदं तत्र चेद्भवति तर्हि समासस्यैव इत्युक्तवन्तः, परन्तु इदानीं जन्मवान् इत्यस्ति, एवं जन्मवान् इत्यस्ति, तत्र जन्मवान् इत्यत्र तावत् किं भवति, अयमपि समुदायः एव जन्मवान् इति, एवं तत्र जन्म अस्य अस्ति इति जन्मवान्, धनम् अस्य अस्ति इति धनवान् इत्यादि रूपाणि भवन्ति। तत्र किं भवति, इदानीं जन्मवान् इत्यत्रापि प्रातिपदिकसंज्ञा न स्यात् इत्यापत्तिः। कुतः इत्युक्ते
जन्मवान् इत्यत्र तावत् तत्र वान् इति मतुप्रत्ययः वर्तते। मतुप्रत्ययान्तत्वात् पूर्वसूत्रेण न भवति, अर्थवत् सूत्रेण प्रातिपदिकसंज्ञा प्रत्ययान्तत्वात्। तथा च अनेन सूत्रेण भवितव्यं चेत् तत्र जन्मवान् इत्यस्ति। यत्र संगाते इत्युक्ते अत्र किं जन्मवान् इति संघाते पूर्वो भागः पदं जन्म इति पदमेव। अत्र यद्यपि सुप्तिङन्तं पदम् इति सूत्रेण पदसंज्ञा नास्ति, परन्तु अन्यत् सूत्रं पदसंज्ञाविधायकं सूत्रम् एकं वर्तते। सर्वनामस्थाने च असम्बुद्धौ इति सूत्रं वर्तते। सर्वनामस्थाने च असम्बुद्धौ इति तेनापि सूत्रेण पदसंज्ञा एव विधीयते। तथा च तत्र जन्मवान् इत्यत्र जन्म इति शब्दस्य सर्वनामस्थाने च असम्बुद्धौ सूत्रेण पदसंज्ञा विद्यते। तथा च किं भवति इदानीं यत्र संघाते जन्मवान् इति संघाते पूर्वभागः पदम् इत्युक्ते जन्म इति पदं तत्र चेद्भवति तर्हि समासस्यैव इत्युक्तत्वात् समासस्यैव पदसंज्ञा भवति चेत् तर्हि जन्मवान् इति शब्दस्य समास प्रातिपदिकसंज्ञा न स्यात्। कुतः? जन्मवान् इति किं समासः सः? नैव, तद्धितवृत्तिः वर्तते। तथा च समासस्यैव इति नियमात् अत्र जन्मवान् इत्यस्य प्रातिपदिकसंज्ञा एव न स्यात्। एवं खलु? तथा च प्रातिपदिकसंज्ञा एव न स्यात् इति आपद्येत। तत्र परन्तु प्रातिपदिकसंज्ञा इष्यते उत न? किमर्थं? जन्मवान् इत्युक्तवान्, यद्यपि जन्मवत् इति स्वीकरोतु, जन्मवत् इति प्रातिपदिकसंज्ञा वर्तते उत न? तदेव तत्र जन्मवान् इत्युक्तवान् तावदेव। जन्मवत् इति तत्र प्रातिपदिकः, तत्र प्रातिपदिकसंज्ञा वक्तव्या तत्र, परन्तु अनेन नियमेन तत्र प्रातिपदिकसंज्ञा न स्यात्। कुतः? भवतु कृष्णस्य प्रश्नम् अवगतवान् अहम्, अनन्तरं वदामि। तत्र जन्मवत् इत्यस्ति, तत्र यत्र संगाते पूर्वो भागः पदं जन्म इति पदं तत्र चेद्भवति तर्हि समासस्यैव यदि नियमः क्रियते तर्हि जन्मवत् इति शब्दस्य प्रातिपदिकसंज्ञा एव न स्यात्। कुतः? समासः न तत् समासपदं न। तथा च तत्र न स्यात् प्रातिपदिकसंज्ञा इत्यापत्तिः। इदानीं कृष्णः पृच्छति, भोः तत्र कृत्तद्धितसमासाश्च इत्यत्र तद्धित इति शब्दस्य ग्रहणं कृतवन्तः। तथा च तद्धितान्तत्वादेव तत्र प्रातिपदिकसंज्ञा भवति, समास इति मास्तु, तद्धितान्तत्वात् भवति खलु। कृत्तद्धितान्त अर्थात् कृदन्तः तद्धितान्तः समासश्च प्रातिपदिक, तत्र तद्धितान्तः इत्युक्तत्वात् तत्र प्रातिपदिकसंज्ञा भवति खलु। एवं खलु? अयमेव प्रश्नः खलु भोः? एवं तथा च तत्र तद्धितान्तत्वादेव तत्र किं भवति? प्रातिपदिकसंज्ञा भवति खलु इति प्रश्ने, भोः तत्र तद्धितान्तः इति सत्यं, तद्धितान्तस्य उदाहरणं भवति दाशरथिः दाक्षिः इत्यादि। तत्र दक्षस्य अपत्यं पुमान् दाक्षिः, दशरथस्य अपत्यं पुमान् दाशरथिः इति। दशरथशब्दात् अत इङ् इति सूत्रेण इङ् इति प्रत्ययः विधीयते। तथा च तत्र इङ् इति प्रत्ययः आगत्य अपत्यार्थे दाशरथिः इति रूपं सिद्ध्यति इति। तथा च तादृशस्थलेषु तत्र किम् अभवत्? दाशरथिः दाक्षिः इत्यादिषु तद्धित इति पदस्य चारितार्थ्यं वर्तते। अर्थात् चरितार्थपदं तत्। अर्थात् चरितार्थं नाम लब्धप्रयोजनं वर्तते। अर्थात् दाशरथिः इत्यत्र तत्र प्रातिपदिकसंज्ञाम् उक्त्वा विरमति, तथा च प्रयोजनं वर्तते।
तत्र तथा च तेन दाशरथिः इत्यादिषु भवति तद्धितान्तत्वादित्युक्तत्वात् परन्तु जन्मवान् इत्यादिषु न स्यात् अवगतं वा अतः चरितार्थं वर्तते चरितार्थम् अर्थात् लब्धप्रयोजनम् ಅಲ್ಲಿ ಪ್ರಯೋಜನವು ಲಭ್ಯವಾಗಿದೆ ಆದ್ದರಿಂದ ತದ್ಧಿತ ಅನ್ನುವ ಪದವು ಇಲ್ಲಿ ಪ್ರವೃತ್ತಿಯನ್ನು ಜನ್ಮವತ್ ಎನ್ನುವಲ್ಲಿ ಪ್ರವೃತ್ತಿಯನ್ನು ಮಾಡಲ್ಲ ಅದು ಪ್ರವೃತ್ತಿ ಮಾಡಬೇಕು ಅಂತಾದರೆ ಎಲ್ಲೂ ಪ್ರಯೋಜನ ಇಲ್ಲದೆ ಇದ್ದಾಗ ಪ್ರವೃತ್ತಿ ಮಾಡುತ್ತದೆ ಆದರೆ ಪ್ರಯೋಜನ ಸಿಕ್ಕು ಆಗಿದೆ ಅವಗತಂಬ ಅಲ್ಲಿ ಪ್ರಯೋಜನ ಸಿಕ್ಕಾಗಿದೆ ಆದ್ದರಿಂದ ಇಲ್ಲಿಗೇನು ಅದು ಹೋಗೋದಿಲ್ಲ ಮತ್ತೆ ಜನ್ಮವತ್ತು ಅನ್ನುವಲ್ಲಿ ಪ್ರಯೋಗವನ್ನು ಅದು ಪ್ರವೃತ್ತಿಯನ್ನು ಮಾಡಲ್ಲ ಆದ್ದರಿಂದ ತಥಾಚ ತತ್ರ ಪ್ರವೃತ್ತಿಂ ನ ಸ್ಯಾತ್ ತತ್ರ ಪ್ರವೃತ್ತಿ ಯದಿ ಪ್ರವೃತ್ತಿಃ ನ ಭವತಿ ಚೇತ್ ತರ್ಹಿ ಜನ್ಮವಾನ್ ಇತ್ಯಸ್ಯ ಪ್ರಾತಿಪದಿಕಸಂಜ್ಞಾ ಕಥಂ ಭವತಿ ಯತ್ರ ಸಂಗಾತೆ ಪೂರ್ವಭಾಗೋ ಪದಂ ಉತ್ತರಭಾಗ ತತ್ರ ಚೇತ್ ಭವತಿ ತರ್ಹಿ ಸಮಾಸಸ್ಯೈವ ಇತ್ಯುಕ್ತತ್ವಾತ್ ತತ್ರ ನ ಭವತಿ ಅತಃ ಅತ್ರ ಕಿಂ ಕರಣೀಯಂ ಅಸ್ಮಿನ್ ನಿಯಮೇ ಕಿಂಚಿತ್ ಪರಿಷ್ಕರಣಂ ಕೃತ್ವಾ ವಕ್ತವ್ಯಂ ಕಿಮಿತಿ ಯತ್ರ ಸಂಗಾತೆ ಪೂರ್ವೋ ಭಾಗಃ ಪದಂ ಉತ್ತರಭಾಗಸ್ತು ಪ್ರತ್ಯಯೋ ನ ತತ್ರ ಚೇದ್ಭವತಿ ತರ್ಹಿ ಸಮಾಸಸ್ಯೈವ ಇತಿ ವಕ್ತವ್ಯಂ ಏವಂ ಖಲು ಅವಗತಂ ವಾ ಯತ್ರ ಸಂಗಾತೆ ಪೂರ್ವೋ ಭಾಗಃ ಪದಂ ಉತ್ತರಭಾಗಸ್ತು ಪ್ರತ್ಯಯೋ ನ ತತ್ರ ಚೇದ್ಭವತಿ ತರ್ಹಿ ಸಮಾಸಸ್ಯೈವ ಇತಿ ನಿಯಮಪರಿಷ್ಕಾರಃ ಕರ್ತವ್ಯಃ ಏವಂ ಯದಿ ನಿಯಮಪರಿಷ್ಕಾರಃ ಕ್ರಿಯತೆ ಇದಾನಿಂ ಪೂರ್ವೋಕ್ತಸ್ಥಳೇಷು ಯತ್ರ ಸಂಗಾತೆ ಪೂರ್ವೋ ಭಾಗಃ ಪದಂ ರಾಜಪುರುಷ ಇತಿ ಸಂಗಾತೆ ಪೂರ್ವೋ ಭಾಗಃ ಪದಂ ರಾಜ ಇತಿ ಪದಂ उत्तरभागस्तु पुरुष इति भागस्तु प्रत्ययो न सः प्रत्ययः न अतः तत्र चेद्भवति तर्हि समासस्यैव इत्युक्तत्वात् समासस्य भवति न तु वाक्यस्य एवम् इदानीं जन्मवत् इत्यत्र कथं परिहारः इदानीं पश्यन्तु उत्तर प्रत्ययं वर्तते इदानीम् अहं किं करोमि पश्यतु एकं नियमं करोमि अहं नियमम् एकं करोमि यदि छात्राः संस्कृतछात्राः भवन्ति चेत् तेषामेव अहं व्याकरणपाठं करोमि इति नियमः वर्तते एवं खलु तेषामेव अहं व्याकरणपाठं करोमि इति नियमः तदा ये संस्कृतछात्राः सन्ति अर्थात् ये छात्राः सन्ति चेत् इदानीं साहित्याध्ययनं के कुर्वन्ति तेपि आगच्छन्ति व्याकरणाध्ययनं के कुर्वन्ति तेपि आगच्छन्ति एवं वेदान्तिनः वेदान्तशास्त्राध्ययनं ये कुर्वन्ति तेपि आगच्छन्ति सर्वेषामपि अत्र प्रवेशः स्यात् एवं खलु इदानीं तत्र नियमपरिष्कारं करोमि अहं ये संस्कृतछात्राः सन्ति ते व्याकरण अर्थात् व्याकरणविषयम् एव स्वीकृतवन्तः तान् प्रत्येव अहं पाठं करोमि इति वदामि एवम् इदानीं भवतां गुरुकुले तावत् अन्ये छात्राः अपि सन्ति व्याकरणविषयकछात्राः इत्युक्ते वेदेशः एवं कृष्णः वर्तते अन्यः अपि वर्तते तत्र यः कोऽपि डित्तः वर्तते डिङ्कः वर्तते परन्तु ते वेदान्तिनः सन्ति वेदान्तविषयम् अध्ययनं भवन्तस्तावत् केवलं व्याकरणविषयक अध्ययनमेव कुर्वन्ति इति मन्यताम् तथा च इदानीम् अहं नियमं किं कृतवान् तत्र ये संस्कृतछात्राः व्याकरणविषयकाः सन्ति तान् एव पाठयामि इत्युक्ते तदा किं भवति ते वारिताः भवन्ति अन्ये यदि ये संस्कृतछात्राः भवन्ति तेषामेव व्याकरणपाठं करोमि इत्युक्ते तर्हि वेदान्तिनः अपि अस्मिन् नियमे अन्तर्भवन्ति एवमेव साहित्यछात्राः तर्कशास्त्राध्ययनछात्राः सर्वेपि अन्तर्भवन्ति इदानीं नियमे परिष्कारं करोमि किमिति परिष्कारं करोमि तत्र ये संस्कृतछात्राः सन्ति व्याकरण अध्येतारः एव सन्ति चेत् तेषामेव पाठं करोमि इति नियमं करोमि तदा अन्ये वारिताः भवन्ति तत्र के भवन्ति वेदेशः एवं कृष्णः एव अन्तर्भवन्ति
एवं खलु एवं तथा च इदानीं प्रकृते अपि पूर्वम् एवमासीत् तत्र यत्र संगाते पूर्वो भागः पदम् उत्तरभागस्तु प्रत्ययो न तत्र चेद्भवति तर्हि समासस्यैव इति इदानीं नियमपरिष्कारः क्रियते नियमपरिष्कारे सति इदानीं जन्मवान् इत्यत्र जन्मवान् इति अस्मिन् नियमे नान्तर्भवति इदानीं पूर्वं यदि संस्कृतछात्राः भवन्ति चेत् तेषां व्याकरणपाठम् इति यदि नियमः चेत् तर्हि तत्र अन्ये छात्राः अन्तर्भवन्ति अस्मिन् नियमे यदि व्याकरणछात्राः वैयाकरणाः एव चेत् तेषामेव पाठः भवति इति चेत् ते वारिताः भवन्ति तद्वत् अत्रापि यदि यत्र संगाते पूर्वो भागः पदं तत्र चेद्भवति इति यदि वदामः तर्हि जन्मवान् इत्यपि अस्मिन् नियमे अन्तर्भवति परन्तु समासस्यैव इति नियमकृतत्वात् तत्र समासः नास्ति इति कृत्वा तस्य प्रातिपदिकसंज्ञा न स्यात् अतः उत्तरभागस्तु प्रत्ययो न इति योज्यम् इदानीं यत्र संगाते पूर्वो भागः पदम् इत्युक्ते जन्मवान् इत्यत्र जन्म इति पदम् उत्तरभागस्तु प्रत्ययो न इति वक्तुं शक्यते वा किं भो नैव शक्यते कुतः मतु प्रत्ययः वर्तते अतः उत्तरभागः प्रत्ययः वर्तते अतः अस्मिन् नियमे अयं शब्दः एव नान्तर्भवति एवं खलु अस्मिन् नियमे एव नान्तर्भवति यदा तावत् उत्तरभागस्तु प्रत्ययो न इति न वदामः तर्हि किं स्यात् अस्मिन् नियमे अन्तर्भूत्वा प्रातिपदिकसंज्ञा न प्राप्यते अनेन अतः उत्तरभागस्तु प्रत्ययो न इति वदामः चेत् तदा किं भवति अस्मिन् नियमे एव नान्तर्भवति यदा नियमे नान्तर्भवति अगतिकागत्या किं भवति तदा तद्धितान्तत्वादेव तद्धितग्रहणादेव तत्रापि किं भवति प्रातिपदिकसंज्ञा भवति एवम् अवगतं खलु कृष्णमहोदय अवगतं खलु एवम् अतः समासग्रहणं कर्तव्यम् इति तत्र वदन्ति एतावदेव अस्मिन् सूत्रे विषयः यद्यपि अर्थात् अस्मिन् विषये अर्थात् अजन्तपुल्लिङ्गप्रकरणे श्रूयते वा अजन्तपुल्लिङ्गप्रकरणे यावान् शास्त्रीयविषयाः आगच्छन्ति यावन्तः शास्त्रीयविषयाः आगच्छन्ति तावन्तः सर्वत्र कौमुद्यां कुत्रापि नागच्छति अयं विशेषः अर्थात् सर्वत्रापि कोऽपि विशेषः परन्तु अत्र प्रतिसूत्रमपि विशेषविषयाः सन्ति विशेषविषय अर्थात् शास्त्रीयविशेषविषयाः प्रतिसूत्रमपि सन्ति अनन्तरं स्त्रीलिङ्गप्रकरणं नपुंसकलिङ्ग हलन्तप्रकरणम् इत्यादिषु एतावान् विषयः नास्ति तत्र परन्तु अत्रैव विशेषः वर्तते भवतु नाम अलम्